श्रीमद् वाल्मीकिरामायणं युद्धकाण्डं त्रिसप्ततितमः सर्गः। ततो हतान् राक्षस पुङ्गवांस्तान् देवान्तकादि त्रिशिरोतिकायान् रक्षोगणास्तत्र हतावशिष्टास्ते रावणाय त्वरिता शशंसुः। ततो हतांस्तान् सहसा निशम्य राजा महाबाष्पपरिप्लुताक्षः। पुत्रक्षयं भ्रातृवधं च घोरं विचिन्त्य राजा विपुलं प्रदद्यो। ततस्तु राजानमुदीक्ष्य दीनं शोकार्णवः सम्परिपुप्लुवानं रतशभो राक्षसराजसूनस्तमिन्द्र जित्वाक्यमिदं बभाषे। न तातमोहं परिगन्तुमर्हसे यत्रेन्द्र जीवति नैरुतेश नेन्द्रारिवा नाभिहतो हि कश्चित् प्राणान् समत्तः समरे विभातुं। पश्याद्य रामं सह लक्ष्मणेन मद्बान निर्भिन्न विकीर्ण देहं गतायुषं भूमितले शयानं शितैशरैर् राचितर सर्वगात्रम्। इमां प्रतिज्ञां शृणु शत्रोः सुनिश्चितां पौरुपदैवयुक्ताम्। अद्यैव रामं सह लक्ष्मणेन सन्तर्पयिष्यामि शरैरमोघैः। अद्येन्द्र वैवस्वत विष्णुरुद्र साध्याश्च वैश्वानर चन्द्र सूर्याः द्रक्ष्यन्तु मे विक्रममप्रिय प्रमेयं विष्णोरिवोग्रं बलियज्ञवाटे। स एवमुक्त्वा त्रिदशेन्द्रशत्रून् आपृच्छ राजानमदीनसत्त्वः। समारुरोहानिलय तुल्यवेगं रथं करश्रेष्ठ समाधियुक्तम् समास्ताय महातेजारथं हरिरथोपमं जगाम सहसा तत्र यत्र युद्धमरिन्दमः। तं प्रस्थितं महात्मानं अनुजग्मुर्महाबलाः संहर्षमाना बहवो धनुः प्रवरपाणयः। गजन् गन्धगता केचित् परमवाजिभिः व्यागृष्ट चिकमार्जार करैष्टैश्च भुजङ्गमैः वराहैक्ष्वपतैः सिंहैरजं जम्बुकैः पर्वतोपमैः काकहंसमयूरैश्च राक्षसाभीमविक्रमाः। प्रासमुद्र निःसृशपरश्वधान्ददातराः भृशुण्डिमुद्गरायष्टिशतघ्निपरि गायुधाः शशाङ्कनिनदैः पूर्णैः बेरीणां चापि निःस्वनैः जगाम त्रिदशेन्द्रारिराजिं वेगेन वीर्यवान् शशङ्कशशिवर्णेन छत्रेण रिपुसूदनः। राज प्रतिपूर्णेन नभश्चन्द्रमसा यथा वीज्यमानस्ततो वीरो हैमैर् हेम विभूषणः चारुचामर मुक्यैश्च मुख्य सर्वधनुष्टमाम् धनुष्मतां स तु दृष्ट्वा विनिर्यान्तं बलेन महतावृतं राक्षसाधिपतिः श्रीमान् रावणः पुत्रमब्रवीत्। त्वमप्रतिरत पुत्र त्वया वै वासवोजितः किं पुनर्मानुषं दृश्यं निहनिष्यसि राघवं। ततोक्तो राक्षसेन्द्रेण प्रत्यगृह्णान् महाशिशः।
ततस्त्विन्द्रजितो अलङ्का सूर्य प्रतिमतेजसा रराजा प्रतिवीर्येण गौरीवाक्ये वार्केण भास्वतां स सम्प्राप्य मातेज युद्धभूमिमरिन्दमः स्थापयामास रक्षांसि रथं प्रति समन्ततः ततस्तु हुतभोक्तारं हुतभुक्सदृश प्रभः जुहुवे राक्षसश्रेष्ठो विधिवन्मन्त्रसत्तमैः स हविर्लाजसङ्कारे सत्कारै अमाल्यगन्ध पुरस्कृतैः जुहुवे पावकं तत्र राक्षसेन्द्रः प्रतापवान् शस्त्राणि शरपत्राणि समिगोत विभीतकाः लोहितानि च वासांसि स्रुवं कार्ण्यायसं तथा स तत्राग्निं समास्तीर्य शरपत्रैः सतोमरैः छागस्य कृष्णवर्णस्य गलं जग्राह जीवतः सकृदेव समिद्धस्य विदुमस्य महाचिशः बभूवुस्तानि लिङ्गानि विजयं यान्यदर्शयन् प्रदक्षिणा वर्तशिखस्तप्त काञ्चन सन्निभः प्रतिका जग्राह पावक स्वयमुत्थितः सोऽस्त्रमाहारयामास ब्राह्ममस्त्र विशारदः धनुश्चाप्मरथं चैव सर्वं तत्राभ्यमन्त्रय तस्मिन्नाहूयमाने श्रे हूयमाने च पावके सार्कग्रहेन्दुनक्षत्रं वितत्रासनभस्थलं सपावकं पावकदीप्ततेजसा हुत्वा महेन्द्रप्रतिमत्प्रभावः स चापबाणास्थिताश्वशूलः स्वेऽन्तर्दधे आत्मानमचिन्तय वीर्यः ततो हयरताकीर्णं पताकाध्वजशोभितं निर्ययो राक्षसबलं नर्दमानं युयुत्सया तेशरैर्बहुभिश्चैत्रैः तीक्ष्णवेगैरलङ्कृतैः तोमरैरङ्कुशैश्चापि वानरान् जघ्नुराघवे रावणिस्तु सुसङ्क्रुद्धस्तान् निरीक्ष्य निशाचरान् हृष्टा भवन्तो युध्यन्तु वानराणां जिगांसया ततस्ते राक्षसा सर्वे जन्तो जयकाङ्क्षिणः अभ्यवशस्ततो घोरं वानरान् शरवृष्टिभिः स तु नालीकनारचैर्गदाभिर्मुसलैरपि रक्षोभिः संवृतसङ्ख्ये वानरान् विचक्रमकर्षः ते वध्यमाना समरे वानरा पादपायुधाः अभ्यवशन्त सहसा रावणिं शैलपादपैः इन्द्रजित्तु तदा क्रुद्धो महातेजा महाबलः वानराणां शरीराणि व्यधमद्रावणात्मजः शरेणैकेन च हरिन् नवपञ्च च सप्त च बिभेदसमरे क्रुद्धो राक्षसान् सम्प्रहर्षयन् सशरैः सूर्यसङ्काशैः शातकुम्भविभूषणैः वानरान् समरे वीरः प्रममात सुदुर्जयः ते भिन्नगात्रा समरे वानरा शरपीडिताः पेतुर्मथितसङ्कल्पाः असुरैरिव महासुराः ते तपन्तमिवादित्यं घोरैर्बाण गभस्तिभिः अभ्यधावन्त संक्रुद्धाः संयुगे वानरशभाः ततस्तु वानरा सर्वे भिन्नदेहा विचेतसः यतता विद्रवन्ति स्म
रुधिरेण समुक्षिताः रामस्य ते पराक्रम्य वानरास्त्यक्तजीविताः नर्दन्तस्ते निवृत्तास्तु समरे सा शिलायुधा समरे सा शिलायुधाः ते द्रुमै पर्वताग्रैश्च शिलाभिश्च प्लवङ्गमाः अभ्यवर्षन्त समरे रावणीं समवस्थिताः तं द्रुमाणं शिलानां च वर्षं प्राणहरं महत् व्यापोहत महातेज रावणि समितिञ्जय ततः पावक सङ्काशै शरैराशि विशोभमैः वानराणामनीकानि बिभेद समरे प्रभुः अष्टादश शरैः तीक्ष्णैः सविद्वा गन्धमादनं विव्यादन नवभिश्चैव नलं दुरादवस्थितं सप्तभिस्तु महावीर्यो मैन्दं मर्मविदारणैः पञ्चभिर्विशिखैश्चैव गजं विव्याद संयुगे जाम्बवन्तं तु दशभिर्नीलं त्रिंशद्भिरेव च सुग्रीवमृषभं चैव सोङ्गदं द्विविधं तया तथा घोरै दत्तवरैस्तीक्ष्णैर् निष्प्राण न करोत्तदा वन्यानपि तदा मुरुन् मुरुयान् वानरान् बहुभिः शरैः अर्धयामास संक्रुद्धः कालाग्निरिव मूर्च्छितः सशरैः सूर्यसङ्काशैः मुमुक्तैः शीघ्र गामिभिः वानराणामनीकानि निर्ममन्तमहारणे आकुलां वानरीं सेनां शरजालेन पीडितां हृष्टसपरया प्रीत्या ददर्श क्षतजोक्षितां पुनरेव महातेज राक्षसेन्द्रात्मजो बली संसृज्य बाणवर्षं च शस्त्रवर्षं च दारुणं ममर्द वानरानीकं परितस्मिन् इन्द्रजिद्बली स्वसैन्यमुत्सृज्य समेत्य तूर्णं महाहवे वानरवाहिनीषु अदृश्यमानशरजालमुग्रं ववर्ष नीलाम्बुदरे यताम्बु ते शक्रजि जिग्दानु दानविशीर्ण देहा मायाहता विस्मर मुन्नदन्तः रणे निपेतुर्हरयोद्रिकल्पा यतेन्द्रवज्राहिहता नगेन्द्रा ते केवलं सन्ददृशु शिताग्रान् बाणान्त्रणे वानरवाहिनीषु या वा विकूढं च सुरेन्द्र चात्र तं राक्षसमप्यपश्यन् ततः स रक्षोऽधिपतिर्महात्मा सर्वादिशोभानगतैः शिताग्रैः प्रच्छादयामास स प्रकाशै विशारयामास च न च वानरेन्द्रान् सशूलनिं स्त्रिशपर वदानि व्याविद्धदीप्तानलसम्प्रभानि सविस्फुलिङ्गोज्ज्वल पावकानि ववर्ष तीव्रं प्लवगेन्द्रसैन्ये ततो ज्वलन सङ्काशैर् बाणैर्वानरयूतपाः ताडिता शक्रजिग्बाणैः प्रफुल्ला इव किं शुकाः तेऽन्योन्य सर्पन्तो निनदन्तश्च विस्मरन् राक्षसेन्द्रास् द्रास्रनिर्भिन्ना नेपेतुर्वानरशभाः उदीक्षमाना गगनं केचिन्नेत्रिषु ताडिताः शनैर्विविशुरन्योन्यं
पेतुश्च जगतीतले हनुमन्तं च सुग्रीवम् अङ्गदं गन्धमादनं जाम्बवन्तं सुषेणं च वेगदर्शिनमेव च मैन्दं च द्विविधं नीलं गवाक्षं गवयं तथा केसरीं हरितोलोमानं विद्युद्दृष्ट्रं च वानरं सूर्योननं सूर्याननं ज्योतिमुखं तथा दधिमुखं हरिं पावकाक्षं नलं चैव कुमुदं चैव वानरं प्रासैशूलैशतैर्बाणैः इन्द्रजिन्मन्त्रसंहितैः विव्याधहरिशार्दूलान् सर्वांस्तान् राक्षसोत्तमः स वै गदाभिहि हरियूतमुख्यान् निर्भिद्य बाणैस्तपनीयवर्णैः ववर्ष रामं शरवृष्टिजालैः स लक्ष्मणं भास्कररश्मिकल्पैः स बाणवर्षैरभि अभिवृत्य अभिवृश्यमानो दारानि पातानि वानच्चिन्त्य समीक्षमानः परमाद्भुतक्षी श्री रामस्ततो लक्ष्मणमित्युवाच असौ पुनर्लक्ष्मण राक्षसेन्द्रो महास्त्रमाश्रित्य सुरेन्द्रशत्रुः निपातयित्वा हरिसैन्यमस्मान् शतैशरैरर्दयात् अर्दयति प्रसक्तं स्वयम्भुवा दत्तवरो महात्मा समाहितो अन्तर्हित भीमकायः कथं नु शक्यो युधि नष्टदे निहन्तुमर्हन् अद्यन्त्रजि उद्यतास्त्रः मन्ये स्वयम्भूर् भगवान् अचिन्त्य तस्यै ततस्त्रं प्रभवश्चयोस्य बाणावपातं त्वमिघाद्य धीमन् मया सहा व्यग्रमणा सहस्व प्रच्छादयत्वेष हि राक्षसेन्द्रः सर्वाधिकसायकवृष्टिजालैः एतच्च सर्वं प्रतिताग्रयशूरं न भ्राजते वानरराजसैन्यम् आवां तु दृष्ट्वा पतितौ विसंज्ञौ निवृत्तयुद्धौ हतहर्षरोषौ ध्रुवं प्रवेक्ष्य यमरारिवास मसौ समासाद्य रणार्घ्य लक्ष्मीम् ततस्तु ताविन्द्रजितोऽस्त्रजालै बभूवतुस्तस्त्र तथा विशस्तौ स चापि तौ तत्र विषादयित्वा ननादहर्षाद्युतिराक्षसेन्द्रः ततस्तदा वानरसैन्यमेवं रामं च सङ्ख्ये सह लक्ष्मणेन विशूदयित्वा सहसा विवेश पुरीं दशग्रीवभुजाभिगुप्तां संस्तूयमानः सतुर यातु दानैः पित्रे च सर्वं हृषितोऽभ्युवाच इत्याशे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 73वः सर्गः